दस्रजाम्। चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् प्रसमद्याम् अश्विनाथ प्रबोधिनीम्। श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् ताम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहो ह्वये श्रियम्। चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः। उपैतुमान् देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे। क्षुत्तिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोधिमसमर्जम् च सर्वाण्यण्डत मे गृहात्। गन्धद्वारान् दुरादर्शान् नित्यमट्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहो ह्वये श्रियम्। मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नः समयस्ये श्रयताम् यशः। गर्दमेन प्रजा भूता मयि सम्भव गर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम्। आपसृजन्तस्निग्धानि जिक्लेतवस मे गृहे निज देवीम् मातरम् श्रियम् वासय मे कुले। आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः। आर्द्राम् यत्करिणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम्। श्रीसूक्तम्। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् विन्देयङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् प्रसमद्याम् अश्विनाथ प्रबोधिनीम्। श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् ताम् सोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहो ह्वये श्रियम्। चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः। उपैतुमान् देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे। क्षुत्तिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोधिमसमर्जम् च सर्वाण्यण्डत मे गृहात्। गन्धद्वारान् दुरादर्शान् नित्यमट्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहो ह्वये श्रियम्। मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नः समयस्ये श्रयताम् यशः।। गर्दमेन प्रजा भूता मयि सम्भव गर्दमा। श्रियम् वासय मे कुले मातरम् पद्ममालिनी। आपसृजन्तस्निग्धानि जिक्लेतवस मे गृहे। निज देवीम् मातरम् श्रियम् वासय मे कुले।